प्रथमः एकांशः प्रभूतमल्पकार्यं वा यो नरः कर्तुमिच्छति सर्वारम्भेण तत्कुर्यात् सिंहादेकं प्रकीर्तितं सर्वेन्द्रियाणि संयम्य बकवत्पतितो जनः कालदेशोपपन्नानि सर्वकार्याणि साधयेत् बह्वासी स्वल्पसन्तुष्टः सुनिद्रः शीघ्रचेतनः प्रभुभक्तश्च शूरश्च ज्ञातव्यः षट् शुनः गुणा अविश्रमं वहेद्भारं शीतोष्णं च न विन्दति स सन्तोषस्तथा नित्यं त्रीणि शिक्षेत गर्धवात् द्वितीयः एकांशः युद्धं च प्रातरुत्थानं भोजनं सह बन्धुभिः स्त्रियम् आपद्गतां रक्षेत् चतुः शिक्षेत् कुक्कुटात् अणुभ्यश्च महद्भ्यश्च शास्त्रेभ्यः कुशलो नरः सर्वतः सारम् आदद्यात् पुष्पेभ्ये इव षट्पदः भूतैराक्रम्यमाणोऽपि धीरो देववशानुगैः तद्विद्वान्न चलेन्मार्गात् अन्वशिक्षं क्षितेर्व्रतम् यद्यपि चन्दनविटपो विधिना फुलकुसुम विवर्जितो विहितः निजवपुषैव परेषां तथापि संतापम् अपहरति छायाम् अन्यस्य कुर्वन्ति तिष्ठन्ति स्वयमातपे फलान्यपि परार्थाय वृक्षः सत्पुरुषा इव